अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा। देवी नारायणीयं दशकं 27 शताक्षि अवतारम्। दैत्यः पुरा कश्चन दुर्गमाख्यः प्रसादितात् पद्मभवात् तपोभिः अवैदिकं वैदिकमप्यगृह्णान् मन्त्रं समस्तं दिवि सज्जयैषीत्। वेदे गृहीते दितिजेन विप्राः श्रुतिस्थिरा विस्मृतवेदमन्त्राः सान्ध्यानि कर्माण्यपि नैव चक्रुः क्षितिस्त्ववेदाध्ययना बभूव। हृतेषु मन्त्रेष्वखिलेषु पूजा यज्ञादिभूमौ न कृतं मनुष्यैः सुराशक्तास्तदलाभखिन्ना दैत्येन युद्धे बलिनादिताश्च। तत्त्वादिवं ते गिरिगह्वरेषु निलीय वर्षाणि बहूनि निन्युः वृष्टेरभावाद्धरणी च शुष्क जलाशयातर्षनिपीडिताभूत्। सर्वे तृषार्ताश्च हिमाद्रिमेत्या त्वां ध्यानपूजानुतिभिर्भजन्तः प्रसादयामासुरनेककोटि ब्रह्माण्डकर्त्रीमखिलार्तिहन्त्रीम्। दृष्टा दयार्द्राक्षिशता त्वमेभिः कृपाश्रुवर्षैरवरार्तमूर्व्यां जलाशयान् पूर्णजलांश्च कर्थ जनाश्रिताक्षित्यभिधां ददुस्ते। क्षुत्पीडितानां च चराचराणां सर्वत्र नानाविधमन्नमिष्टं स्वादूनि मूलानि फलानि चादाः शाकम्भरीति प्रथिता ततो भूः। दैत्यस्तु विघ्नाय समस्तमस्त्रशस्त्रैः ससैन्यः प्रहरन् वपुस्ते रणाङ्कणे सायकविद्धगात्रः शशब्दमूर्व्यां तरुवत्पपात। स चासुरात्मा खलु वेदमन्त्रान् चिरं पठस्त्वामभिवीक्षमाणः गतायुराविश्य परात्मनि त्वम् अवापमुक्तिं मिषतां सुराणाम्। वेदान् हृतानब्जभवानने त्वं पुनश्च निक्षिप्य जगत्सुरक्षां कृत्वानुतादैव गणैर्नरैश्च तुष्टातिरो भूः करुणार्द्रनेत्रा। भक्तस्य वै दुर्गतिनाशनी त्वं सुखप्रदा दुर्गमहन्त्री मातः दुर्गेति नाम्ना विदिता च लोके विचित्ररूपास्तव देवि लीलाः। कोऽप्यस्ति चित्ते मम दुर्गमोऽयं ज्ञातस्त्वया नैव मया तु देवी यसन्ततं द्रुह्यति मे तमाशु संहृत्य मां रक्ष नमो नमस्ते। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्दूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती।
माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् सौवर्णसिंहासनः संस्थितां शिवां त्रिलोचनां चन्द्रकलावतंसिकां शूलं कपालं निजवामहस्तयोः तदन्ययो खड्गमभीतिमुद्रिकाम् पाण्योर्ददानं मणिभूषोज्ज्वलां सुवासनं माल्यविलेपनाञ्चितं प्रसन्नवक्त्रां परदेवतां मुदा ध्यायामि भक्त्या वनशङ्करीं हृदि ततश्च तेन नेत्राणां निरीक्षिष्यामि यान् मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः ततोऽहमखिलं लोकम् आत्मदेहसमुद्भवैः भरिष्यामि सुराशाकैः आवृष्टेः प्राणधारकैः शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते जय आदिपराशक्ति की जय।